ॐ नमो भगवते वासुदेवाय दशकं रण्ड भगवद्रूपवर्णनम् सूर्यस्पर्तिकिरीटमूर्ततिलक प्रोत्पासि पालान्तरम् तारुण्याकुलनेत्रमात्रहसितोल्लासम् सुनासापुदम् गण्डोद्यन्मकरावकुण्डलयुगम् कण्डोज्ज्वलत्तौ स्तुभम् त्वं वनमाल्यहारपडल श्रीवै सद्विप्रं भजे केयूराङ्गदकङ्गणोकमहारत्नाङ्गुलीयाङ्गिद श्रीमद्बाहुचतुष्प्रसङ्गद गदाशङ्खारि पङ्गेरुवा काञ्चित् काञ्चन काञ्चिलाञ्चितलसपीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छितं यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनाद् कान्दं कान्दिनिदानतोऽपि मधुरं माधुर्यदुर्यादपि सौन्दर्योत्तरतो सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवनेन तस्य कुदुदं तृष्णादिविष्णो विभो तत्तादृं मधुरात्मकं तव बभू सम्प्राप्य सम्बन्मयी सा देवी नास्ते स्वभक्तेष्वी ते विभो प्रेमस्थैर्यमयाद् चाबलबलाद् चाबल्यवातो लक्ष्मीस्तावगरामणीयग हृदये परेष्वस्थिरेदि अस्मिन् अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपदे एकीर्तनरसासक्ता वि भक्ता जनाः तेष्वेषा वसति स्थिरैव दैदप्रस्तावदत्तादरा एवं बोधमनोदा नव सुधा निश्चिन्दसन्दोहनं त्वद्रूपं परिचिद्रसायनमयं चेतोहरं शृण्वतां सद्य प्रेरयति मतिं मदयते ्यासिञ्चत्यभि क्षीतबाष्पविसरै आनन्दमोचो हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयादृशोत्तमदरो योगीश्वरैर्गीयते सौन्दर्यतरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषै लभ्यारमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाविदं तत्तुरेत्यफलं यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्तदया सुदूर्खमदरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सददम् स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपडल अन्याचर्य निर्यन्मलाभ बोधे भक्तिपथे तवाप्युच्चिददाम् आयान्ति किं तावदां तिष्ठ्वा तर्कपथे परं तव बभूव ब्रह्माख्यमन्ये पुनः बहुभिः विचिन्त्य सिद्ध्यन्दि त्वद्भक्तिस्तु त्वद्भक्तिस्तुकतारसामृतचरि निर्मज्जनेन स्वयं सिद्ध्यन्दी विमलप्रबोधपदवीम् अक्लेशदस्तन्वदी सत्यसिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पथ प्रेम प्रौढिरसात्रदा द्रुतधरं मातालयादीश्वर नारायणाखिलगुरो भगवन् नमस्ते